आं भगिनि। आम्। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति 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 शांति। ओम नमो गुरुभ्यो नमः। अस्तु, धन्यवाद। नमः सर्वेभ्यः। नमः। नमस्ते महोदय। नमस्ते भगिनि। नमस्ते नमस्ते महोदय। नमस्ते भगिनि। एकनिमिषम् अहं शेर् करोमि। अभ्यासं कुर्मः वा? आं महोदय। अत्र प्रयोज्यकर्तुः नास्ति, केवलं प्रयोजककर्ता। अतः द्वितीया तृतीया विषये चिन्ता मास्तु। हर्षा भगिनी, तदनन्तरं रुकु भगिनी, रोहिणी भगिनी, तदनन्तरं राजश्री भगिनी। क्रमेण गच्छामः। हर्षा भगिनी आरम्भं करोति वा? ओके। वानरः फलं पतित वानरः वानरः तत्र केवलं प्रयोजककर्ता अस्ति। ओके। वानरः फलं पातयति। सम्यक्। वानरः फलं पातयति। धन्यवादः। प्रकोष्ठः मार्जयति कर्मकारः। कर्मकारः मार्जयति तत्र दशमगणधातु वा? सम्यक्। ओके ओके। कर्मकारः प्रकोष्ठं मार्जयति। सम्यक्। श्लोकः स्मरति शिक्षिका। शिक्षिका श्लोकः स्मारयति। श्लोकः वा? श्लोकः स्मारयति। कर्मपदम्, अत्र कर्मपदं भवति, अतः श्लोकं स्मारयति। सम्यक्। कूपी ददाति उमेशः। उमेशः कूपीं दापयति। सम्यक्। अत्र अनुस्वारः अस्ति, किन्तु अहं न जानामि किमर्थं न दृश्यते इति। बहुवारम् अहं प्रयत्नं कृतवती, अनुस्वारः तत्र अस्ति। अतः कूपी इति न, कूपीमेव अत्र अस्ति। भोजनं करोति मातुलः। मातुलः भोजनं कारयति। सम्यक्। दर्शकाः हसन्ति। विदूषकः दर्शकान् हासयति। हासयति।
किमर्थं हासयति? आत्वं भवति तत्र निच् प्रयोगे न न न, अत्र हसन्ति इति अस्ति किल आनिजन्तरूपे, हासयति किमर्थम् अत्र हासयति? विदूषकः एकवचन तदपि हासयति। प्रयोजककर्ता अत्र एकवचने अस्ति, अतः कर्मपदमपि तम् अनुसरति। सम्यक्। प्रशांत महोदय। महोदय। नमस्ते महोदय। नमस्ते। स्यूतः क्रीणाति। स्नूषा स्यूतः क्रीणाति। स्यूतः क्रीणाति वा? स्नूषा स्नुषा। स्नूषा इस् अ नेम्। क्रीणाति। स्नूषा नाम अस्ति। न न न, अस्तु वदतु निजन्तरूपं किम् इति। न स्मरामि। अस्तु, चिन्ता मास्तु महोदय। रोहिणी भगिनी प्रयत्नं करोति वा? स्यूतः क्रीणाति। स्नुषा स्यूतं क्रापयति। क्रापयति विशेष धातुः। क्रीणाति क्रापयति। यथा द्या इति भवति, तदनन्तरम् आकारः अस्ति इति कारणेन तत्र पकारस्य आगमः भवति, द्यापयति इति भवति किल, तादृशं क्री धातुः क्रा इति भवति। अत्र आकारः अस्ति इति कारणेन तत्र पकारस्य आगमः भवति, अतः क्रापयति। अस्तु, राजश्री महोदय। वस्तूनि आनयति ननान्दा। ननान्दा वस्तूनि आदौ नयति इत्यस्य निजन्तरूपं किम् इति चिन्तयतु, तदनन्तरम् आयोजयतु। नयति नाययति, आयोजयित्वा आनाययति। आनाययति। इदानीं सम्पूर्णवाक्यं। ननान्दा वस्तूनि आनाययति। सम्यक्। ननान्दा वस्तूनि आनाययति। प्रशांत महोदय, इदानीं प्रयत्नं करोति वा? सैनिकाः कुम्भकर्णः तिष्ठति। सैनिकाः कुम्भकर्णं न स्मरामि। तिष्ठति इत्यस्य निजन्तरूपं किम्? अनुजः पुस्तकं तत्र किं करोति? Keeping the book there. The brother is keeping the book there.
What is for keeping the book? ता धातु स्थापयति स्थापयति। इदानीम् अत्र उद् इति उपसर्गः योजयित्वा अत्र सन्धिकार्यं भवति, अतः उत्थापयति। इदानीं वदति वा सम्पूर्णवाक्यं किम्? सैनिकाः कुम्भकर्णम् स्थापयन्ति। उत्थापयति। अत्र इस् न आगच्छति। उपसर्गयोः योजयित्वा तत्र सन्धिकार्यं भवति इति कारणेन अत्र उद् योगः स्थापयति, उत्थापयति। अस्तु। एतेषु वाक्येषु प्रयोजककर्ता अस्ति, कर्मपदमस्ति, तदनन्तरं क्रियापदमस्ति। प्रयोज्यकर्तुः नास्ति, किन्तु प्रयोजककर्तुः अपि भवति। सामान्यतया तृतीया विभक्त्यां भवति। ओह्, एकमपि अस्ति अत्र। सर्वे अपि अस्तु। पेटिका नुदति। दशवाक्यानि अहं कृतवती। किं भगिनि? एकः शङ्का अस्ति। उत्स्थापयति उत्थापयति इति कः सन्धिः तत्र? तत्र अस्ति, सकारं स्था न अत्र पूर्वसवर्णसन्धि इति चिन्तयामि। अत्र स्था इति विषयः तत्र विशिष्टनियमः अस्ति अत्र। अतः सकारः गच्छति, तत्र तकारः आगच्छति। उत् इति उपसर्गम् अस्ति किल? उद् अस्ति किल? उद् एव उपसर्गः। उद् तदनन्तरं उद् उपसर्गः, तदनन्तरं करीच इत्यनेन तत्र उत् भवति। तदनन्तरम् उत् योगः स्थापयति। पूर्वसवर्णसन्धि इत्येव चिन्तयामि। तत्र सर्वदा मम सन्देहः भवति, पूर्वसवर्णसन्धि वा नो चेत् एकनिमिषं परसवर्णसन्धि वा इति। सूत्राणि अहं न जानामि। न सूत्राणि नास्ति भगिनि। तत्र विशेषनियमः अस्ति तस्मिन् विषये। तदपि स्था इति धातुविषये विशेषनियमः अस्ति। अतः सकारस्य स्थाने अत्र तकारस्य आदेशः भवति। एकनिमिषम्, अहं सन्धिपुस्तकमेव स्वीकृत्य आगच्छामि। महोदय, प्रथमसन्धिः सत्त्वसन्धिः। तकारस्य परे सकारः भवति। तस्मात् कारणात् दकारः becomes तकारः again. तदनन्तरं स्थापयति। तवर्गः तुगागमः। तत्र व्यञ्जनसन्धिः तुगागमः इति अहं चिन्तयामि। I think it is पूर्वसवर्ण एव। पूर्वसवर्णसन्धि एव तत्र भवति। एकनिमिषम्, अहं सन्धिपुस्तकमेव स्वीकृत्य आगमिष्यामि। एकनिमिषम्।
Actually, I don't remember Purva Savarna Sandhi. What I don't remember half the rules. Purva Savarna, I think it is which para parapada varambe hakaraga अस्ति किल. That is Purva Savarna. But in Purva Savarna, this is a special thing, I think. No, Purva Savarna Sandhi, जश् अधिकं हकार अस्ति तत्र पूर्व सवर्ण संधि भवति. पूर्व सवर्ण संधि मध्ये तत् स्पेशल नियम I think. Repeat sandhi once, like we all together. That would be good, I guess. पूर्व सवर्ण संधि एव तत्र उद्दिति उपसर्ग परस्य स्था धातोः स्तम्भ धातोश्च आदौ स्थितस्य सकारस्य सकारादेशो भवति. अत्र पेज नंबर 44. अत्र विशेष नियमः अस्ति. पूर्वसवर्णसन्धिः एव. अत्र आदौ उद् इति उपसर्गः भवति. तदनन्तरं दकारस्य स्थाने तकारः भवति. अतः उत् योगः स्थानम्. तदनन्तरम् अत्र तकारः सकारस्य मध्ये नूतन तकारस्य आगमः भवति. अतः उत्थानम् इति भवति. The Nutana Takaramapi I thought was Tugagama. Nava? No. Okay. So अत्र सन्धि पुस्तके अस्ति. सर्वे अनन्तरं पश्यन्तु. पेज नंबर 44 मध्ये अस्ति. अस्तु धन्यवादः. विशेषनियमः. स्था इति धातुः तस्य विशेषनियमः अस्ति इति कारणेन तत्र उत्थापयति इति भवति. सकारस्य स्थाने तकारः आगच्छति. न तकारः न, तकारस्य आगमः एव अस्ति अत्र मध्ये. अतः उत्थापयति इति भवति. किन्तु वयं उत्थापयति इति अपि लेखितुं शक्नुमः. उत्थापयति इति अपि लेखितुं शक्नुमः. ओके. So it's a vikalpa रूपम्. रूपद्वयम् अस्ति अत्र. अतः एव पूर्वसवर्णसन्धि इति कारणेन एव. अस्तु. सन्धिविषयः सर्वदा एकवारं दृष्ट्वा एव पुनः स्मरणं कर्तुं शक्नुमः. अस्तु. समासः सुलभतरः. सन्धि अपि आगच्छति भगिनि. अभ्यासमेव आवश्यकम्. So confusing. अभ्यासः अस्ति चेत्. अस्तु. इदानीं पश्यन्तु सर्वे. पेटिका नुदति. सर्वे अपि प्रयत्नं कुर्वन्तु. सेवकः इति अस्ति. सेवकः पेटिका नोदयति. सेवकः पेटिकां नोदयति. अत्र कर्मपदं भवति. अस्तु. What is nudati? Nudati means pushing. Oh. अस्तु. सर्वे एतत् दृष्टवन्तः वा? किमपि प्रश्नः अस्ति वा? तत्र हासयति. तत्र हस् धातु इस् अकर्मक धातु. तस्मिन् विषये पठिष्यामः. आदौ अत्र द्वितीया वा तृतीया वा इति जानन्तु.
तदनन्तरं वयं कुर्मः अत्र बुद्ध्यर्थकधातुः वा नो चेत् बोधर्थकधातु वा किम् इति आदौ द्वितीया इत्युक्ते अत्र किं किं भवति गमयति आगमयति गत्यर्थकः इत्युक्ते केवलं गच्छति आगच्छति इति न मूव्मेण्ट् अत्र अस्ति इति अर्थः अतः यापयति अपि गच्छति इति एव अर्थः प्रापयति रीच्ड् इति अर्थः सञ्चारयति आटयति द्वयमपि वाण्डरिङ्ग् इति अर्थः अनुसारयति इत्युक्ते फालोयिङ्ग् इति अर्थः वहति आम् इदानीं वहति विषये वयं न चिन्तयामः अपवादः अतः अनन्तरं वहति अपि गत्यर्थकधातुः एव किन्तु अत्र अपवादः अस्ति इति कारणेन तृतीयायां भवति वहति नयति आनयति त्रयः अपि गत्यर्थकधातवः किन्तु अत्र अपवादः अस्ति सूत्रम् अस्ति अत्र गत्यर्थकधातौ वहति नयति आनयति त्रयः अपि तृतीयायां भवति इति प्रयोज्यकर्तुः तत्र तृतीयायां भवति इति अतः गमयति आगमयति प्रापयति यापयति प्रापयति सञ्चारयति आटयति अनुसारयति ये सर्वे अपि गत्यर्थकधातवः द्वितीयायां भवति महोदय द्वितीया तृतीया विषये किञ्चित् पुनः वदतु महोदय अत्र प्रयोजक अस्तु वयम् उदाहरणं पश्यामः एकनिमिषम् अत्र अध्यापकः छात्रं पाठं पाठयति अत्र अध्यापकः इति प्रयोजककर्ता छात्रम् इति प्रयोज्यकर्ता पाठं कर्मपदं पाठयति अपि क्रियापदम् अतः प्रयोजककर्ता द्वितीयायाम् अस्ति अनन्तरं किम् अस्ति अध्यापकः छात्रेण पत्रं लेखयति तत्र छात्रेण तदपि प्रयोज्यकर्ता किन्तु तृतीया विभक्त्याम् अस्ति किमर्थम् अत्र द्वितीया किमर्थम् अत्र तृतीया इत्युक्ते सामान्यतया निजन्तवाक्ये प्रयोज्यकर्ता सर्वदा तृतीयायाम् एव भवति किन्तु अत्र पञ्च धातवः सन्ति पञ्चस्थलेषु अत्र द्वितीयायां भवति पञ्चस्थलेषु किं किं पञ्चस्थलेषु इत्युक्ते गत्यर्थकधातवः बुद्ध्यर्थकधातवः भोजनार्थकधातवः शब्दकर्मकधातवः तदनन्तरम् अकर्मकधातवः सामान्यतया प्रयोज्यकर्ता तृतीयायां भवति किन्तु सूत्रमस्ति अत्र पञ्चस्थलेषु द्वितीयायाम् एव भवति प्रयोज्यकर्ता इति कुत्र कुत्र इत्युक्ते एतेषु स्थलेषु एतेषु पञ्चस्थलेषु अपि सर्वदा प्रयोज्यकर्ता द्वितीयायाम् एव भवति उदाहरणं पश्यामः गत्यर्थकधातवः विषये अत्र रामः वनं गच्छति इति अस्ति सर्वदा वयं जानीमः यत्र यत्र क्रियापदं गच्छति इति अस्ति तत्र सर्वदा कर्मपदं भवति एव द्वितीयायाम् एव भवति बालकः मन्दिरं गच्छति बालकः देवालयं गच्छति बालकः पाठशालां गच्छति अत्र सर्वत्र किं श्रूयते इम् इम् इत्येव श्रूयते क्रियापदात् पूर्वं तत्रापि तादृशमेव अत्र प्रयोज्यकर्ता कर्मपदं प्राप्नोति अतः सर्वदा प्रयोज्यकर्ता गत्यर्थकधातौ द्वितीयायाम् एव भवति कोऽपि प्रयत्नं करोति वा एतत् वाक्यं
कैकेयी रामं वनं गच्छति नो कैकेयी रामं वनं गमयति सः अत्र किम् अस्ति केवलं रामः वनं गच्छति इति अस्ति रामा गोस् टु द फारेस्ट् इति किन्तु अत्र कैकेयी रामं वनं गमयति अत्र राममपि कर्मपदम् अतः द्वितीयायां भवति कैकेयी रामं वनं गमयति कैकेयी मेक्स् रामा टु गो टु द फारेस्ट् ओके अतः द्वितीयायां भवति अतः गमयति गमयति इति रूपं क्रियापदम् अस्ति चेत् द्वितीयायाम् एव भवति स्पष्टं वा आम् आम् कर्मपदं भवति वा किं महोदय द्वे कर्मपदे भवति वा रामं वनं द्वयमपि कर्मपदम् Oh, Mahodaya, I am awestruck by Pandini's intelligence and, brilliance. It's just unbelievable, when you think, I can't even express my, more than the listening, I'm just so amazed how he thought about all these things, 3,000 years ago. My God, brilliant. I'm sorry, I was so excited. And we are struggling to go through this. राजश्री महोदय भवती प्रयत्नं करोति वा भरतः अयोध्याम् आगच्छति कैकेयी भरतं अयोध्याम् आगमयति सम्यक् so Kaikeyi makes Bharata to come back to Ayodhya she is only making him to come back तादृश अर्थः अतः गमयति आगमयति प्रशान्त महोदय द्वयमपि प्रयोज्यकर्तुः तत्र द्वितीयायां भवति हनुमान् लङ्कां याति रामः हनुमानं लङ्कां याति गमयति याति इत्युक्ते गच्छति इत्येव अर्थः तस्य रूपं किं भवति न याति या धातुः आकारान्त धातुः याति या इति आकारान्त धातुः दा इति आकारान्त धातुः अस्ति किल तस्य रूपं किं भवति स्था किं भवति स्थापयति अत्र किम् अस्ति कस्य वर्णस्य आगमः अस्ति यथा स्था तादृशं या स्थापयति या स्थापयति नो स्थापयति किल स्था अपि आकारान्त धातुः तादृशं या सो सा तस्य रूपं स्थापयति या तस्य रूपं किम् यापयति पकारस्य आगमः भवति स्मरन्तु आकारान्तः धातौ सर्वदा पकारस्य आगमः भवति केवलं पा धातौ यकारस्य आगमः भवति अतः पाययति इति भवति अन्येषु आकारान्त धातुषु
पकारस्य आगमः एव भवति अतः या याति यापयति सम्पूर्णवाक्यं किम् रामः हनुमानं लङ्कां यापयति हनुमानं न हनुमन्तं हनुमान् तस्य द्वितीय विभक्तिरूपं हनुमन्तं लङ्कां यापयति so Ramah makes a Hanuman to go to Lanka iti artah Harsha Mahoday रामः लङ्कां प्राप्नोति वानरसेना सो प्राप्नोति अपि अत्र आप धातुः उपसर्गः प्र अस्ति प्रयोगः आप ओके सो वानरसेना रामं लङ्कां प्रापयति प्रापयति यथा काद् धातुः केवलम् अयति योजनीयं खादयति तादृशम् आप योगः अयति आपयति उपसर्गः प्र अस्ति अतः प्रापयति वानरसेना रामं लङ्कां प्रापयति सम्यक् रोहिणी महोदय वने वानराः सञ्चरन्ति सुग्रीवः सुग्रीवस्य वने न वने वने एव तिष्ठति अत्र किमपि परिवर्तनं न भवति सुग्रीवः वने वानराणि सञ्चारयन्ति किमर्थं वानराणि वानराः एव रैट् द्वितीय वानराः रामः शब्दस्य द्वितीय बहुवचनं किम् बहुवचनं वानरान् सुग्रीवः वने वानरान् सञ्चारयति अत्र सुग्रीवः प्रयोजककर्ता एकवचने अस्ति अतः क्रियापदमपि एकवचने सञ्चारयति इति अस्ति वानरान् that is बहुवचनं so सञ्चारयति सञ्चारयन्ति no न सर्वदा क्रियापदं प्रयोजककर्तारम् एव अनुसरति प्रयोज्यकर्ता विषये चिन्ता मास्तु सर्वदा क्रियापदं प्रयोजककर्तारम् एव अनुसरति अत्र प्रयोजककर्ता सुग्रीवः एकवचने अस्ति अतः क्रियापदमपि एकवचने एव what is the meaning of this sentence Sugrivah vane what does that mean Sugriva is making the Vanaras I got it so Sugriva is the one who is making them to wander in the forest yes astu रुक्महोदय आं भगिनि राजश्री भगिनि you lost your chance भगिनि अहं विस्मृतवती वा did I forget you yeah I didn't get no okay then okay it's okay I will अस्तु करोतु भगिनि राजश्री भगिनि Mahodaya, you do, I'll do next. I lost track. I'm not sure. I have only 6, I think, in this slide. This is the last one.
भवती भरतः अयोध्याम् आगमयति तत् अस्तु अस्तु Okay. भवती करोति महोदय। ओके हनुमान् औषधं प्राप्तुम् अटति सुषेणः सुषेणः हनुमन्तम् औषधं प्राप्तुम् आटयति सम्यक् औषधं प्राप्तुम् आटयति अत्र अतः केवलं प्रयोजककर्ता प्रयोज्यकर्ता क्रियापदम् इत्येव विषये अवधेयं ददतु सर्वे अन्ये किमपि पदानि अत्र वाक्ये अस्ति चेत् किमपि परिवर्तनं न भवति अत्र प्रयोजककर्ता हनुमान् क्षम्यतां सुषेणः प्रयोजककर्ता अतः प्रथमाविभक्त्यां भवति तदनन्तरम् औषधं कर्मपदमेव तदेव स्वीकुर्वन्तु प्राप्तुमपि तदेव स्वीकुर्वन्तु अत्र हनुमान् एव प्रयोज्यकर्ता अतः तत्र द्वितीयायां भवति तदनन्तरं क्रियापदम् अटति तत् आटयति इति भवति निजन्तरूपं तद् प्रयोजककर्तारम् अनुसरति इति कारणेन सुशेषणः एव प्रयोजककर्ता अतः आटयति इति अस्ति अतः मध्ये किमपि अन्ये पदानि सन्ति चेत् तस्य परिवर्तनं किमपि न भवति तदेव स्वीकुर्वन्तु किमपि संशयः अस्ति वा अस्तु अतः एतेन क्रमेण स्मरन्तु that's why I took this story एतेन क्रमेण गच्छति आगच्छति एतत् सर्वं स्मर्तुं शक्नुमः एतेन एव क्रियापदानि इति गत्यर्थकदातवः गत्यर्थकदातवः ये सर्वे अपि सो कः भेदः बोध्यर्थकदातवः इत्युक्ते क्रियापदमेव भिन्नः भवति किल क्रियापदमेव भिन्नः भवति no the भेदः between lik dhatuhu and pat dhatuhu in which I mean किमर्थं lik dhatoho विषये तृतीया प्रयोज्यकर्ता तृतीया विभक्तौ भवति सो एतत् विहाय गत्यर्थकः बुद्ध्यर्थकः भोजनकर्तः एतत् सर्वं पञ्च स्थलेषु अत्र अस्ति किल तत् क्रियापदानि विहाय किमपि भवति तत् सर्वे अपि तृतीयायामेव भवति Okay, so lik dhatuhu na it doesn't fall in the bodhya. Na. Astu. Okay. तस्मिन् विषये वयं पश्यामः. Okay. राजश्री महोदय. वानरसेना हनुमन्तम् अनुसरति. सुग्रीवः वानरसेनां हनुमन्तम् अनुसारयति. सम्यक्. सुग्रीवः वानरसेनां हनुमन्तम् अनुसारयति. So Sugriva is making the Vanarasena to follow Hanuman इति अर्थः. अतः एतानि क्रियापदानि स्मरन्तु. एतदेव गत्यर्थकदातवः. बुद्ध्यर्थकदातवः. हर्षा भगिनी प्रयत्नं करोति वा? आम् महोदय. शिष्यः श्लोकार्थं बोधति. गुरुः शिष्यं श्लोकार्थं बोधयति. सम्यक्. गुरुः शिष्यं श्लोकार्थं बोधयति.
अर्थः कः? अर्थः टीचर making Shishya to learn the artham of the sloka. सम्यक्. To learn the artham of the shloka. प्रशांत महोदय. अर्जुनः गीतां बोधयति। कृष्णः अर्जुनं गीतां बोधयति। रुकु महोदय, कृपया म्यूट् करोति वा? चिन्तयामि. धन्यवादः भगिनि. भवान् उक्तवान् किल कृष्णः अर्जुनं गीतां बोधयति. अर्थः कः? Krishna makes Arjuna understand or make him understand Gita. और उसका बोध कराते हैं. Makes him realize Gita. Understand Gita. Makes him to understand the Gita, make him to know the Gita. So bodhayati इत्युक्ते अवगच्छति इत्यपि अर्थः अस्ति, जानाति इत्यपि अर्थः अस्ति. रोहिणी महोदय. कुमारः मन्त्रार्थं वेत्ति. वेति तस्य निजन्तरूपं वेदयति. वेदयति. गणेशः कुमारं मन्त्रार्थं वेदयति. वेदयति अपि बोधति एव समानार्थकः. तत्र किमपि अन्य अर्थः नास्ति. बोधयति वेदयति द्वयमपि समानार्थः एव. धातुः कः? धातु विद् धातु. धन्यवादः. गणेशः कुमारं मन्त्रार्थं वेदयति. So Ganesha is making the Kumar to learn the mantra or to understand the mantra. Who is next? Ruku Mahodaya. Yeah. Shivah Vishayam Janati Shankarah. So Shankarah Shivam Vishayam Janati Nyadatuhu. Nyapayati. Samyak. Nyapayati. Shankarah Shivam Vishayam Nyapayati. Nyapayati means teachers, is it? No. To make him know. So Shankarah makes Shiva to know about something, some Vishaya. So Janati means knowing, right? So Nyapayati ityukte make him to know. I'm getting confused with Tamil Nyabagapadtu. Yeah. No, that is Marathi. Nyapa means that word only. True, Bhagini. Nyapayati, it sometimes get confused with the Tamil word. But Marathi only for remembering. And Nyapayati means getting to know, make him to know something. Mahodaya, I get, when I'm trying to say something in Sanskrit, I get only Spanish words. I talk to my God. With him, I'm trying to tell him something and then the Sanskrit word comes. It happens. So who is next? Ahamba. I don't know whose chance. Oh, okay.
So now who did this Shivaha Vishayam Janati? Rukku Mahodaya. Okay, then you are the next beginning. Oh, acha. Sheela Sarvam Avagachati Matamahi. Matamahi Sheelam Sarvam Avagamayati va. Avagamayati. Samyak. Oh. अस्तु तावदेव अत्र अत्र पश्यतु अत्र बोधति वेदयति द्वयमपि अर्थः समानं भवति द्वयस्य अर्थः किं जानाति इति एकः अर्थः भवति नो चेत् अवगच्छति इति एकः अर्थः भवति अतः बोधयति वेदयति तस्य अर्थः समानार्थः जानाति अवगच्छति अतः तदपि तत्र चत्वारः क्रियापदानि बोधयति वेदयति ज्ञापयति अवगमयति निजन्तरूपं नो चेत् अनिजन्तरूपं किमपि स्वीकुर्वन्तु स्मरन्तु किमपि रूपं Mahodaya, so these nijanta rupani aupadeshika datavah na, so adideshika datava eva. So nutana dhatuः किल आतिदेशिकधातवः. Okay, so tatah पाणिनेः धातुपाठे न भवति. Okay. अत्र बुद्ध धातुः इति एव भवति पाणिनि धातुपाठे बोधि इति धातुः न भवति. परन्तु निजन्तरूपं दत्तं nijanta, like when you go on the filter thing and nijanta rupe it's the something is given but the all the lakaras not given, I think. All the lakaras are there, Bhagini. No, for the nijanta rupa api? Nijanta rupa asti kila. Everything is diyate. Everything is wow. Yeah, everything is there. It's there. No, bhavati kartari. बुद्ध इति धातु स्वीकुर्वन्तु तत्र कर्तरि अस्ति भावकर्मणे अस्ति निजन्तकर्तरि अस्ति अत्र आतिदेशिकधातुः बोधि तस्य लकाररूपं सर्वाणि सन्ति अत्र कृदन्तरूपाणि अपि सन्ति. कृदन्ते. No, is this the original Ashtadhyayi or when they input it they filled in all of this? Because somebody is putting it in the Nilesh Mahodaya eva krutavan. Yeah, so this is not the original Ashtadhyayi. He has added all this, right? अष्टाध्यायी केवलं पुस्तकरूपेण एव अस्ति किल वेब्सैट् नास्ति अतः भवान् एव निर्मितवान् सर्वं. So in the original, see the Bodhayati is not in the Aupadeshika 2000 Dhatavah. It is not in that. परन्तु अस्माकं साहाय्यं करोति. Okay. अतः सर्वं भवान् निर्मितवान् अत्र. So the original Ashtadhyayi book, this dhatu is not there, but this Mahodaya has done it. Okay. In the website it is there. In the website he has made everything available. Okay. So he's expanding that his dhatu patah. Satyam. Astu. अतः अत्र बुद्ध्यर्थकधातौ केवलं चत्वारः धातवः सन्ति तत्सर्वं स्मरन्तु. बोधयति वेदयति ज्ञापयति अवगमयति. आगमयति अत्र गत्यर्थकधातुः अवगमयति बुद्ध्यर्थकधातुः भेदः अस्ति किल अतः स्मरन्तु. आगमयति गत्यर्थकः avagamayati buddhyartakah. So the upasarga is making the difference. One more thing. So are these the only buddhyartaka dhatavah? There are some more, but this is what primarily used. Okay. Pradhanyataya
एतदेव, अतः अहं तदेव स्वीकृतवती। प्रथमवारं पठितुं समये बहवः क्रियापदानि मास्तु, अतः अत्र गीताप्रवेशे एते एव सन्ति, तदेव अहं स्वीकृतवती। अस्तु, भोजनार्थक दातवः। हर्षा महोदय, भवत्याः अवसरः वा? हर्षा महोदय अस्ति वा? अस्तु, प्रशान्त महोदय, भवान् करोति वा? भग्नहस्तः अनुजः कदलीफलं खादति। अग्रजः अत्र भग्नहस्तः इस् अ विशेषः। ओके, विशेषणम् इति अस्ति किल, लैक् ऑब्जेक्टिव, इट इस् द ऑब्जेक्टिव ऑफ अनुजः। ओके, so if anujah comes in which vibhakti, that same vibhakti bhagnahastah will also come. Okay, भग्नहस्तं अनुजं कदलीफलं खादयति। पुनः एकवारं वदतु। अग्रजः भग्नहस्तं अनुजं कदलीफलं खादयति। सम्यक्। प्रग्रहस्तः भग्नहस्त, fractured hand. Okay, so it's an objective atra, anujah. So anujah's hand is fractured hand, so he's being made to eat by the brother. प्रग्रहस्तः, so प्रग्रम हस्तं यस्य सः, like a बहुव्रीहि। अहं समासं न जानामि, अहं न जानामि, अतः भवती एव किं वदति तदेव अहं स्वीकरोमि। अहं इवन् सन्धिं न जानामि। This is so confusing, Mahodaya, but it is so brilliant. I'm just Harsha Mahodaya. अतिथिः फलरसं पीबति भगिनी। So pa dhatu special विशेषः भगिनी अतिथिं फलरसं पाययति। सम्यक्। रुकु महोदय। युवती मधुरम् अश्नाति। अग्रजा युवतीं मधुरम् अश्नापयति। न अश्नाति, अत्र अश् धातुः। अश्नाति, नो निजन्तरूपः कः? यथा पट् तादृशम् अश्। सो अश्नायति। अश् धातुः। ओके, आश्नयति। I don't know, न जानामि। एकनिमिषं। पट् धातुः, तस्य निजन्तरूपं किं भवति? पाठयति। आदौ धातु वदतु, निजन्तधातुः वदतु। पाटि। पाटि, पट् पाटि। अश् आशि। आशीयति। न पट् पाटि। पाटि किं भवति? पाठयति। अश् आशि किं भवति? आशयति। आशयति। अत्र पाति इति धातुः अस्ति, पाट् स्वीकुर्वन्तु, तदनन्तरम् आयति योजयतु, पाठयति। भवती उक्तवती वेरी क्लियर्ली। चिन्ता मास्तु। नो एकः सो अश् धातुः which gana is it? न
It belongs to, I think, Shna. Shna iti tasya vikarna pratyayah bhavati. Ninth gana, perhaps. Okay. We'll look it up. Yeah, Shna. Krayadi gana eva. Okay. अस्तु. अतः अग्रजा युवती मधुरम् आशयति. The nakara, what happened? Ashnati, nati become the nakara lopam. नकारस्य लोपः भवति निजन्तरूपे. Oh. See, that is called a vikarana pratyaya based on विकर्ण प्रत्ययः तस्य लोपः भवति अतः. Ashayati. So actually ashayati meaning looks like desire something, na? Asha. आम् सत्यं. But it is actually meaning ashnati means eating, no? Eating. My God, it's very difficult. Understand the meaning. Ashayati. Rajashri Mahodaya, some of us like eating. So No. I mean, when you look at it, it's like ashayati means desire, something like that. I would have thought. Maduram. I think even that meaning is there. Asayati, Asaya, it has that also meaning also, right? That's what I'm saying. This sentence exactly it can mean that also. No? That she desires Maduram sweets. Mm-hmm. I don't know. I mean, I'm asking. भवितुम् अर्हति. Think so. No, see, some of us like eating so much with it. अस्तु रोहिणी भगिनी. वृषभाः सस्यानि भक्षन्ति. कृषकः वृषभान् सस्यानि भक्षयन्ति. प्रयोजककर्ता. भक्षयति. अहमपि अत्र दोषः कृतवती. भक्षयति एव भवति. भक्षयन्ति न. एकनिमिषम्. भक्षयति एव. भक्षयन्ति न भवति. इन्पुट् टूल् अपि. भक्षयति. कृषकः प्रयोजककर्ता, अतः भक्षयति एव. अस्तु. हर्ष महोदय. राजर्षि महोदय कृतवान्. राजर्षि महोदय अवसरः वा? राजर्षि महोदय. शान्त महोदय. बटुः मोदकं घसति. बण्टुः न बटुः न बटुः एव. बटुः इत्युक्ते बालकः. अस्तु. बटुः मोदकं घसति. नर्मदा बटुं मोदकं घासयति वा? घासयति. घासयति इत्युक्ते खादति एव. सर्वमपि खादति इत्येव अर्थः. अतः अत्र खादति, पिबति अपि भवति. अन्ये सर्वे अपि खादति इत्येव अर्थः. अश्नाति, भक्षति, कसति, सर्वे अपि खादति इत्येव अर्थः. अतः पञ्चक्रियापदानि स्मरन्तु. पञ्च न, चत्वारः एव न, पञ्चः एव अस्ति. अस्तु, पञ्चः एव. खादति, पिबति, अश्नाति, भक्षति, गसति. पञ्चक्रियापदानि भोजनार्थकक्रियापदानि. किमपि संशयः अस्ति वा?
महोदय। शब्दकर्मक धातवः तत्र केवलं त्रयः धातवः एव अधियोगः इ पठ श्रु एते धातवः किमपि वाक्येषु दृश्यते चेत् तत्र शब्दकर्मक धातुः इत्येव अर्थः। तत्र कर्मपदं शब्दरूपं भवति। कर्मपदं ग्रन्थः, वेदः, श्लोकः, गीतं, काव्यं, वार्ता, गद्यं, पद्यं ये सर्वे अपि अत्र कर्मपदं भवति चेत् तत्र शब्दकर्मक धातौ एतदेव भवति। पठति, शृणोति, अद्य अधीते ये त्रयः धातवः एव अत्र भवन्ति। अतः किमपि वाक्ये ग्रन्थः अस्ति वा शब्दकर्मक धातुः इति स्मरन्तु। तादृशमेव वेदः अस्ति वा शब्दकर्मक धातुः एव। श्लोकः, गीतं, काव्यम्। अतः क्रियापदमपि पश्यन्तु, किन्तु यदा अत्र वेदः अस्ति, श्लोकः अस्ति, झटिति शब्दकर्मक धातुः एव इति निर्णयं कुर्वन्तु। ओके, अत्र पूर्वं वयं बुद्ध्यर्थक धातौ श्लोकार्थं मन्त्रार्थम् इति दृष्टवन्तः। केवलं श्लोकः मन्त्रः इति न, मन्त्रार्थं श्लोकार्थम् इति अस्ति, किन्तु अत्र केवलं श्लोकः केवलं मन्त्रः इति भवति। अतः शब्दकर्मकः वाक्ये किमपि वाक्येषु ग्रन्थः अस्ति वा, वेदः अस्ति वा, श्लोकः वा, गीतं वा, काव्यं वा, वार्ता, गद्यं, पद्यम् एतेषु किमपि अत्र कर्मपदम् अस्ति चेत् तद् शब्दकर्मक धातुः। तत्र केवलं त्रयः धातवः एव सन्ति। अधीते, तदनन्तरं पठति, शृणोति। शृणोति, पठति, अधीते। कस्याः अवसरः, नो चेत् कस्य अवसरः? भवन्तः एव क्रमः किम् इति स्मरन्तु। छात्रः वेदम् अधीते, आचार्यः आचार्यः छात्रं वेदम् अध्यापयति। अधीतयति, अध्यापयति, तस्य निजन्तरूपम् अध्यापयति। स्मरन्तु, किञ्चित् भिन्नः भवति। अनिजन्तरूपम् अधीते, किन्तु निजन्तरूपम् अध्यापयति। महोदय, धातूनां त्रीणि धातवः धातूनां नाम एव शब्दकर्म धातवः। आम्, किमर्थं चेत् तस्य कर्मपदं शब्दः भवति। अत्र कर्मपदं शब्दरूपमेव भवति। शब्दरूपम् इत्युक्ते ग्रन्थः, वेदः, श्लोकः, गीतं, काव्यं, something वार्ता, that you say, something you say. Yeah, some words. Huh. God, it's brilliant the way he has classified. Actually, एतानि एव वा न अन्यपदानि अपि सन्ति वा? शब्दरूपम् इत्युक्ते एतदेव प्राधान्यतया एतदेव अहं दृष्टवती, किमपि अन्यत् अहं न दृष्टवती। अतः एतदेव अहं चिन्तयामि। अत्र इतिवृत्तम् अपि अस्ति, अहं न योजितवती। अत्र इतिवृत्तम् इत्युक्ते ईवेण्ट् इति अर्थः। अत्र नत्वनिजन्तपुस्तके अस्ति बहवः उदाहरणानि, तत्र इतिवृत्तम् इति अपि अस्ति। See, I think we should take it that it is never, it's only धातु केवलं त्रयः एव अस्ति किल, तदेव स्वीकुर्वन्तु। अध्यापयति, पाठयति, श्रावयति।
So the adhyapayati is the e dhatuhu. So e yogaha aya will be yeah. अत्र क्रमः अस्ति अत्र अष्टाध्याय्यां गत्वा भवती इच्छति चेत् अत्र क्रमः अस्ति कथं तादृशं भवति इति विषये अत्र अस्ति. Okay, it's easy to understand. We just have to see adhi e aya, so we have to think like that. Yeah, so कर्तरे अस्ति किल तत्र निजन्तकर्तरे किम् इति तत्र अत्र अस्ति बहवः सोपानानि भवति अत्र दीयते एतादृशं भवति इति अत्र अस्ति. अतः इदानीं मम अवसरः इति अहं मन्ये. एकनिमिषं. हर्षा भगिनी कृतवती वा, रोहिणी भगिनी कृतवती वा? राजश्री भगिनी अहं न जानामि, अतः एवं बालकः पद्मं पठति. पद्यं बालकः पद्यं पठति. पिता बालकं पद्यं पाठयति. सम्यक्, पद्यं पाठयति. रोहिणी भगिनी भवत्याः अवसरः वा? I think it is Prashant Mahodaya किल? प्रशांत महोदय भवतः अवसरः वा? He did first. He did adhyapayati. Okay, so Madhulani Geetam Shrunoti Vimala. Vimala Matulani Geetam Shravayati. मातुलानि गीतं श्रावयति. अत्र अपि अनुस्वारः अस्ति किन्तु न दृश्यते. अतः विमला मातुलानि गीतं श्रावयति. अतः त्रयः क्रियापदानि एव स्मरन्तु. किमपि संशयः अस्ति वा? स्पष्टं वा? स्पष्टमेव महोदय. धन्यवादः. अकर्मकदातवः. तत्र अनिजन्ताः अकर्मकदातवः यत्र प्रयुक्ताः तादृशेषु वाक्येषु कर्मपदं न भवति. अत्र कर्मपदमेव नास्ति किल. अनिजन्तरूपे कर्मपदमेव नास्ति. केचन धातुषु कर्मपदं न भवति. किन्तु यदा ते च धातवः अनिजन्त अकर्मकः इत्युक्ते के धातवः? उदाहरणं क्रियापदं वदतु. क्रियापदं वदतु. असति रोदयति. अस्ति भवति तिष्ठति. तादृशं धातवः अकर्मकधातवः. कर्मपदं नास्ति. यदा ते च धातवः निजन्ताः भवन्ति तदा तेन युक्तानि वाक्यानि सकर्मकानि भवन्ति. सो अत्र अनिजन्तायाम् अकर्मक ये धातवः सन्ति ते सर्वे निजन्तरूपे सकर्मकं प्राप्नुवन्ति. अतः तन्नाम प्रयोज्यकर्तुः द्वितीयायां भवति. उदाहरणं किम्? वृद्धः उपविशति. कस्याः अवसरः? कस्य?
मम Rajesh? युवकः वृद्धम् उपवेशयति. युवकः वृद्धम् उपवेशयति. अत्र वृद्धः उपविशति तत्र कर्मपदं नास्ति. उपविशति इत्युक्ते कुत्र उपविशति इत्येव वयं प्रष्टुं शक्नुमः. कुत्र उपविशति, किन्तु तत्र युवकः वृद्धम् उपवेशयति. युवकः इस् मेकिंग द वृद्धा टू सिट. सो हू इज ही मेकिंग टू सिट? तस्य प्रश्नस्य उत्तरम् अत्र अस्ति कर्मपदरूपेण. अतः एव निजन्तरूपे कर्मपदं भवति. अकर्मकधातुः अस्ति चेदपि तत्र कर्मपदं भवति निजन्ते. सकर्मकं प्राप्नुवन्ति इति अर्थः. अस्तु, कस्याः अवसरः? रुकुमहोदय वा नो चेत् मम अवसरः. वृक्षः वर्धते, कृषिकः वृक्षं वर्धयति. So the वृक्षं वर्धयति. So api the Atmanepada dhatu has become Parasmaipada. सम्यक्. सर्वदा परस्मैपदीरूपमेव अत्र उभयपदिनः अस्ति, किन्तु वयं परस्मैपदीरूपमेव स्वीकुर्मः. अत्र तस्य उपयोगः एव अधिकः अस्ति इति कारणेन. वृक्षः वर्धते, अत्र आत्मनेपदीरूपं परस्मैपदीरूपं भवति निजन्ते. वर्धयति, कृषिकः वृक्षं वर्धयति. So this is different from, sort of just a karmani prayoga, because there it's always atmane pada. Right? Yeah. I mean, I'm saying the concept is different. निजन्ते अपि कर्मणिपदरूपम् अस्ति, कर्मणिपदरूपं, किन्तु वयं न तत्र प्रविशामः. अस्तु, अहं केवलं 2 उदाहरणमेव स्वीकृतवती. I thought okay. Shamyatam. I actually made it this one, but slideshow मध्ये अत्र विस्मृतवती template सर्वम् अत्र. अस्तु, भवान् भवती कोऽपि पठति वा एकमेकं वाक्यं स्वीकृत्य? महोदय प्रश्नः. So there are only 3 things that you said where the buddhyarthakah, gatyarthah, and what was the other? Whatever it is, there were only 3 of them. Bhojanarthakah, Bhojanam, Bodhyam, and Gatyarthakah. Shabdakarma, Shabdakarma datavah, Akarmaka datavah, Pancha. पञ्चस्थलेषु प्रयोज्यकर्ता द्वितीयायां भवति. अस्तु, अत्र एकमेकं वाक्यं स्वीकृत्य. पुत्री औषधं पिबति माता. माता पुत्रीं औषधं पाययति. सम्यक्. अनन्तरं बालिका पतति, सखी बालिकां पातयति. अत्र एकः विषयः, क्रियापदमपि कीदृशधातुः इति वदन्तु. अत्र हर्ष महोदय पिबति इति अस्ति किल, कीदृशधातवः? भोजनार्थकः. सम्यक्. प्रसाद महोदय पतति?
Patati is falling. Gatyatmak. पतति अत्र कर्मपदमेव नास्ति किल बालिका पतति अतः अकर्मक अकर्मक धातुः पतति अत्र प्रश्नः वयं न प्रष्टुं शक्नुमः किल बालिका पतति इत्युक्ते कुत्र पतति वेर् डिड् शी फाल् इति एव वयं प्रश्नं कर्तुं शक्नुमः रैट् अत्र कर्मपदस्य प्रश्नः न भवति कर्मपदमेव नास्ति अतः अकर्मकधातुः पतति अकर्मकधातुः मम अवसरः वा चिन्तयामि भवत्याः अवसरः इति एव चिन्तयामि पाचकः अन्नं पचति स्वामी स्वामी पाचकेन अन्नं पाचयति दट् इस् टु भोजनार्थक न न न भोजनार्थक इत्युक्ते अत्र पाचकेन इति न भवति किल आम् आम् अत्र तृतीयायाम् अस्ति तृतीया सामान्यतया अत्र निजन्तरूपे तृतीयायामेव प्रयोज्यकर्ता भवति पाचक पचति इति भोजनार्थक धातुः न केवलं खादति न खादति नास्ति क्षम्यताम् अश्नाति पिबति तदनन्तरं भक्षति किम् अस्ति अश्नाति पिबति भक्षति किमस्ति तदनन्तरं खादति अपवादः खादति तत्र न भवति भोजनार्थके न भवति तदपि तृतीयायां भवति यथा वहति नयति आनयति अपवादः भवति गत्यर्थकस्य तादृशं खादति भोजनार्थकस्य अपवादः अतः एव अहम् आदौ टेबल् एव स्वीकुर्वन्तु इति उक्तवती तत्र चार्ट् एव स्वीकुर्वन्तु तत्र कुत्र द्वितीया भवति कुत्र तृतीया भवति तस्मिन् विषये एव अवधेयम् आवश्यकम् अतः कीदृशधातवः इति चिन्तयामः चेत् भ्रमः भवति अतः क्लासिफिकेशन् कृतवती एतत् सर्वं तृतीया एतत् सर्वं द्वितीया इति अतः अत्र भोजनार्थकः भोजयति घासयति पाययति भक्षयति आशयति एतत् सर्वं तदेव भोजनार्थकविषयाः खादति इति भवति चेत् तृतीयायां भवति अत्र पश्यतु अपवादः अपि अत्र अस्ति खादयति आदयति आदयति अपि भोजनार्थकधातुः एव किन्तु अपवादकारणेन आदयति खादयति द्वयमपि तृतीयायाम् एव भवति अत्र पचति इति धातुः महोदय दर्शयति जल्पयति दर्शयति मीन्स् तदपि अपवादः भवति अत्र अपवादः अतः द्वितीयायां भवति अतः एव एतत् चार्ट् एव पश्यन्तु तदनन्तरं वयम् अभ्यासं कृत्वा कृत्वा आगच्छति तदनन्तरं भवन्तः कर्तुं शक्नुवन्ति ओ एतत् भोजनार्थकधातुः एतत् बुद्ध्यर्थकधातुः इति किन्तु आदौ कुत्र भवति प्रयोज्यकर्ता किं भवति तदेव मुख्यम् अत्र परीक्षायां प्रयोज्यकर्ता द्वितीयायां भवति वा तृतीयायां भवति एव पृच्छन्ति कीदृशधातुः इति न पृच्छन्ति अतः आदौ द्वितीयायां भवति वा तृतीयायां भवति वा इति स्मरन्तु तदनन्तरम् अभ्यासं कृत्वा कृत्वा आगच्छति ओ एतद् भोजनार्थकधातुः एतद् गत्यर्थकधातुः एतादृशं वयं स्मरन्तुं शक्नुमः अतः
अतः पचति इति धातुः भोजनार्थक न, केवलं भोजति पिबति। अहं निजन्तरूपं न स्वीकृतवती, अनिजन्तरूपम् एव स्वीकृतवती स्मर्तुम्। अतः भोजति, पिबति, तदनन्तरम् अश्नाति, भक्षति, भक्षति, गासति। गासति अपि न आवश्यकं, चत्वारः एव स्मरन्तु, तत् पर्याप्तम्। अतः भोजति, पिबति, सो एकं खादनकार्यम् अनन्तरं पानकार्यम्। अतः भोजति, पिबति, तदनन्तरम् अश्नाति, भक्षति। अश्नाति, भक्षति अपि भोजति इत्येव अर्थः। चत्वारः क्रियापदानि स्मरन्तु, पर्याप्तम्। अस्तु, तदनन्तरं कस्य अवसरः? माला गीतां शृणोति अम्बा, अम्बा मालां गीतं श्रावयति। शब्द शब्ददातवः, शब्दकर्म धातुः, शब्दकर्म धातुः, सम्यक्। अस्तु, अनन्तरं I think मम अवसरः। पुत्रः नगरं गच्छति, पिता पुत्रं नगरं गमयति। गत्यर्थक धातुः, गम्लु धातुः। सम्यक्, गत्यर्थक धातुः। तदनन्तरं अवसरः रविः इति वृत्तं लिखति। न, तस्मात् पूर्वम् अस्ति किल। प्रतिवेशिनी शाटिकां पश्यति। अग्रजा प्रतिवेशिनीं शाटिकां दर्शयति। सो दर्श इति तत्र अहं विस्मृतवती तस्मिन् विषये वक्तुम्। अत्र दर्शयति, पश्यति, पश्यति, जल्पति, द्वयमपि द्वितीयायामेव भवति। अपवादः, अपवादः, तदपि अपवादः। जल्पति, पश्यति सर्वदा द्वितीयायां भवति। जल्पति इत्यर्थे chatting, chatting. What? I didn't understand. I'm sorry. What? Chatting. Chatting. धन्यवादः। अतः पश्यति इति धातुः अपि द्वितीयायां भवति, धातुः अस्ति इति कारणेन। रविः इति वृत्तं लिखति। शिक्षिकः रविणा इति वृत्तं लेखयति। अत्र लेखयति इति धातुः अतः एव तृतीयायां भवति इति। रविना इति, रविः रविना इति भवति। सामान्यतया सर्वदा प्रयोजकर्तुः तृतीयायामेव भवति, अतः एव। अत्र लेखयति अति किमपि स्थलेषु नास्ति किल। गत्यर्थके अपि नास्ति, भोजनार्थके अपि नास्ति लिक् धातु, अतः तृतीया एव। ज्येष्ठपुत्रः आपणं प्राप्नोति। मातुलः, मातुलः ज्येष्ठपुत्रम् आपणं प्रापयति। I am not able to see that. प्राप्नोति, प्रापयति. So that is गत्यर्थक। आम्, सत्यं, गत्यर्थक।
So gachati sah prapnoti tadrisham smarantu. Going somewhere and reach that place. Sah prapnoti iti api gatyartaka dhatuhu. मार्जारः मूषकं भक्षति. गृहस्वामी मार्जारं मूषकं भक्षयति. आम्, भोजनार्थक धातुः भक्षयति, अतः द्वितीयायां भवति. तस्य अर्थं किं? गृहस्वामी मार्जारं मूषकं. मार्जारः इत्युक्ते केट्, आम्, मूषकः इत्युक्ते मौस्. So he is making the cat to eat the mouse. Guraswami. मार्जारं मूषकं भक्षयति. अस्तु. And प्रतिवेशिनी इत्युक्ते neighbor. अस्तु. ओ आपणिकः मूर्तिं I think अनुस्वारः अस्ति इति अहं मन्ये. मूर्तिं ओके. आपणिकः मूर्तिं नयति. ग्राहकः आपणिकं मूर्तिं नाययति. आपणिकं न आपणिकेन. किमर्थं? अपवादः इत्युक्ते आपणिकेन मूर्तिं नाययति. गत्यर्थकधातुः एव नयति, किन्तु अपवादः, अतः तृतीयायां भवति. अतः गत्यर्थकधातुः तस्य अपवादः त्रयः अस्ति क्रियापदानि. नयति, आनयति, वहति. तदपि वहति अपि भवति. अस्तु. So nayati here means grahakah, the customer. What is the meaning? Customer is making the shopkeeper carrying to carry the statue, murti. So anayati means bringing, nayati means carrying or taking iti arthah. So the customer is making the shopkeeper to carry the murti. So tasmin vakye vahati or vahayati you can use that also here. Instead of nayati, if you put vahati, that also means the same. Okay. So vahayati iti bhavati. Maybe after the class I will include one more slide and maybe add that statement, that sentence also, vahati also, because you have three apavadaha for the gatyartaka dhatuhu: nayati, anayati and vahati. Okay. किमपि संशयः अस्ति वा? अतः अत्र लिखति, पचति, तत्र तदनन्तरं नयति, तत्र प्रयोज्यकर्ता तृतीयायां भवति. This abhyasah is very useful, Mahodaya. I mean, the prayojana vishaye. Very useful. Dhanyavadah. Dhanyavadah, Bhagini. But I have to I forgot to do the animation for this slide. No. At least it should show only the question. No, that's okay. I mean, that's okay. We tried not to look at the answers. Yeah. Thank you. Dhanyavadah, Bhagini. So अत्र अस्ति, बहवः अस्ति, किन्तु प्रेषयति अपि गत्यर्थकधातुः एव. किन्तु यावत् शक्यं तावत् स्मरन्तु.
मुख्यः किं तत्र अभ्यासे अस्ति ते एव मुख्यक्रियापदानि अनन्तरं भवन्तः इच्छन्ति चेत् तत्र प्रेषयति तदपि स्मर्तुं शक्नुमः किन्तु बुद्ध्यर्थक तावदेव ज्ञापयति बोधयति अवगमयति वेदयति so कैकेयी भरतम् अयोध्यां प्रेषयति okay. अत्र प्रेषयति इति अस्तु इदानीं मास्तु शब्दकर्मकः तत्र धातुः अहं बाणयति गदयति इत्यपि अस्ति किन्तु ये त्रयः एव मुख्यः अतः अहं तदेव स्वीकृतवती अभ्यासे पाठयति श्रावयति अध्यापयति अत्र बाणयति इत्युक्ते मेकिंग साउंड गदयति इत्युक्ते थंडर स्टॉर्म थंडर so bhanati is different from banayati huh bhanati like shwanah bhanati like barking किं भगिनि बणति इति एकः शब्दः अस्ति बनति वा बनति श्वानः बनति I thought no like the barking of the dog so that is maybe I'm wrong I will look it up I thought it was bhashati iti bhavati bhashati oh okay bhashati means barking bhashati oh okay maybe I thought bhashati ityukte barking okay banati aham na janami no maybe the sha the line in the center I have trouble seeing so I might have missed it banati shunakah bhashati tad bhavati okay gadayatu अपर्मक किमपि गदयति इत्युक्ते थंडर okay शब्दः किल सो थंडर तदपि भवति किन्तु पाठयति श्रावयति अध्यापयति त्रयः एव मुख्यक्रियापदानि अतः गतयति इति प्रयोगः गदयति इन्द्रः मेघं or something इति गदयति इत्युक्ते थंडरिंग इति अर्थः Indra is making the thunder. Indra is making the cloud to make thunder, perhaps? तादृशं वक्तुं शक्नुमः. Yeah, I can say Indrah Megam Gadayati. But you need one more. Gadayati, it's a sakarmaka dhatu or akarmaka dhatu? Gadayati is sakarmaka dhatu, but the original dhatu for gadayati is gad. I think it is I think it is sakarmaka eva. Gadayati. Gadayati. Gadayati sakarmaka dhatu eva iti chintayami. Kam gadayati. तादृशं वयं चिन्तयामः चेत् तत्र कर्मपदं भवति. पश्यामः. So it's gada dhatuh. Gada dhatuh. To have thunderstorm. Churadiganasya dhatuh. अस्ति वा? दशमगणे अस्ति वा? दशमगणे अस्ति. So स्वार्थे निजन्ता अस्ति. आम्. स्वार्थे निच् भवति. सकर्मक धातुः एव. किन्तु उदाहरणम् अहं किमपि योजयामि इदानीं किमपि न अतः अस्तु रयति मनसि
अस्तु रोहिणी महोदय भवती तदनन्तरम् एकनिमिषं स्लैड् अन्यत् स्लैड् आगतवती अभ्यासवर्गस्य अतः शब्दकर्मधातवः इत्युक्ते पाठयति श्रावयति अध्यापयति अकर्मक बहवः सन्ति अतः अहं केवलं योजितवती एतादृशानि धातवः सन्ति अकर्मक इति अस्तु तावदेव वयं एकां क्रीडां क्रीडामः वा क्रीडा किमपि संशयः अस्ति वा न महोदय न महोदय अस्तु अत्र काहूट् इति एका क्रीडा अस्ति अहं शेर् करोमि भवन्तः सर्वे क्रीडन्तु एकनिमिषम् अत्र गेम् पिन् भवति अत्र kahoot. एकनिमिषम् किमपि भवति न जानामि किमर्थम् इति अत्र गेम् पिन् अत्र kahoot.it इति टैप् कुर्वन्तु ब्रौसर् मध्ये तदनन्तरं तत्र पिन् एतदेव एतत् पिन् अपि तत्र टैप् कुर्वन्तु kahoot.it अत्र ब्रौसर् मध्ये kahoot www.kahoot.it तत्र गत्वा अत्र गेम् पिन् तदपि टैप् कुर्वन्तु ओके संस्कृत क्रीडा आम् ओ वाव भवती कृतवती वा ऐ एम् स्टिल् वेटिंग फॉर द पार्टिसिपेंट्स इति भवती तत्र we do no you have to log in किल अत्र ब्रौसर् मध्ये टैप् करोतु भगिनी ओके www.kahoot.it इति टैप् करोतु तदनन्तरं गेम् पिन् पृच्छति तत्र अस्ति गेम् पिन् 866823 I am in
आशा महोदय अस्ति, रुकु भगिनी अपि अस्ति, Okay. प्रशान्त महोदय, प्रशान्त महोदय अस्ति वा? I will see if I can enter one moment. भवान् अपि join करोतु. There's somebody else, Anjana Devi. अहं न जानामि का इति. अंजना देवी, रोहिणी भगिनी एव वा? नो चेत् भवती गतवती किल? Yeah. Rohini Mahodaya has left and Rajeshri Mahodaya also has left. I don't know who it is anyway. Oh, Yeah. Where you can see the name, who else is there? प्रशान्त महोदय. Yes. Okay, I'm putting my name now. One moment. अस्तु, आरम्भं कुर्मः वा? Astu Mahodaya. Okay. Do we stay on that other screen? Oh, okay. Oh, question 5, 4, 3, 2, 1. Oh, नेक्स्ट्, कीदृशः प्रत्ययः? अत्र स्क्रीन् कलर् अस्ति किल? 4 कलर्स्. किमपि अत्र उत्तरं तथैव चिन्वन्तु. तद्गतः वा, स्त्री वा, सनादिः वा, तिङ् प्रत्ययः वा? Oh, okay. So which is which? भवन्तः स्क्रीन् तत्र अस्ति किल? Yeah. There are 4 colors, right? Yeah. 4 colors it will be showing. So you have to choose the answer of that color. Answer of that color, but okay. So if the answer is atra sanadi pratyayah, you have to choose that mustard color there. How on do the you know? screen. It didn't say what it was. It just had the triangle and all that stuff. It didn't have the pratyayas. एवं वा? अत्र answer न दृश्यते वा? Answer न दृश्यते. At least in my screen, answer न दृश्यते. हासा महोदय, भवत्याः स्क्रीन् तत्र? We saw the 4 colors. No. Yeah, you have the 4 colors, right? And so then you look at the at the Zoom screen, look at the question and choose the answer on your screen. Zoom screen. But the answer. No. See, atra Zoom madhye mama screen drishyate kila, right? So you read the question from here, but choose the answer in your screen. Oh, okay. We have to go between the 2 screens. Okay. Yeah. So in the Zoom, you are able to see my screen kila. Atra Tadita is in red color, Stree is in blue color, Sanadi is in mustard color, Ting is in green color. So if Sanadi is the answer, choose that mustard color on your screen. Okay. Mahodaya, Brihat kartum shaknoti va? Bhavadaha. Mama. I can't see. I can't read all this. Okay, maybe then I will read the answer also. Then you will be able to choose. Is that okay? Yeah, I don't know. Yeah, but on my screen, nothing is happen. It says time is up. Yeah, time is up, right? You didn't choose it, so you have to go to Kamalam screen. So read the question from the Zoom screen, then choose the answer on your screen. Okay. Okay. But you have to remember the answer color. Yeah. If the answer is in mustard color, you have to choose the mustard color. If you think the answer is the red one, you have to choose the red one, like that. Okay. Avagachanti va? Yeah. Avagatam. But it just, if you can. But the problem is, Rukumade, the problem is I tried to increase the size, but I couldn't. That's why it's in this size. Okay. Yeah.
I'll read out the answer. I'll read out like, the red one is this one, blue color is this one. Like that, I will read out the answer then. Okay, Okay? okay, okay. Okay, we will try the next one. So, prayojaka karta dash vibhaktihi bhavati. Dvitiya red, Shashti blue, Tritiya mustard, Pratama green. So, prayojaka karta will come in what vibhakti? Prathama vibhakti. Oh. The time got over. Okay, let me do one thing then. I will increase the time. I think Yeah, because I of got the answer. I got it in time. For a change. Otherwise, I will do one thing, Mahodaya. I will share this Kahoot game with you all. You can play it as solo also. Okay, okay. Okay. Maybe I will post it in the Signal group or or maybe in the end of the slide only I will post the link of this game. You can play solo game. Solo player can do it. Okay, okay. It will be like a practice also then. Yeah. It's good, Mahodaya. Thank you. Appreciate it. Yeah, very nice. For the Sandhis also, it is there. For the Sandhi and other grammar portions, it is also there. Kahoot game, No, Mahodaya. I just created for this Nijanta one. Okay. You have created. You did that. Mahodaya, you did that? Are you an IT person? Are you like a programmer or you? No, not at all. Wow, you're a game creator. No, I learn languages. This is what I do. I'd love to do that, but time asti ched aham karomi. किन्तु इदानीं केवलं निजन्तविषये अहं कृतवती नत्वस्य समये अपि अहं चिन्तितवती करोमि इति किन्तु समयः न अभवत् अतः न कृतवती. Wow. But I'll try to create maybe for the future lesson plans. I'll try to create the Kahoot game. This is really nice. Dhanyavad, Mahodaya. Very nice. So I'll post the link in the slide only. Okay. Maybe you can play it later and see. Okay, it will be like a good practice also for you all. So this is your day job, huh? Creating games. No. When I was okay, I'll stop the recording so that we can talk about rest of the things.